अथार्गलास्तोत्रम् ॐ अस्य श्री अर्गलास्तोत्रमन्त्रस्य विष्णोरिः अणष्टवछन्दः श्रीमहालक्ष्मीर्देवता श्रीजगदम्बा प्रीतये सप्तशते पाठाङ्गत्वेन जपे विनियोगः। ॐ नमः चण्डिकायै। मार्कण्डेय उवाच ॐ जयन्ती मङ्गलाकाले भद्रकाले कपालिनी दुर्गा क्षमा शिवा दात्री स्वाहा सुधा नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतादिहारिणी जय सर्वगते देवी कालरात्रि नमोऽस्तुते। मधुकैटभवेद्रावे विधात्रे वदे नमः। रूपं देहि जयं देहि यशो देहि यशो जहि महिषासुरनिर्नाशे भक्तानां सुखदे नमः। रूपं देहि जयं देहि यशो देहि यशो जहि रक्तबीजपदे देवी चण्डमुण्डविनाशिनी रूपं देहि जयं देहि यशो देहि यशो जहि शुम्भस्य वरशुम्भस्य धूम्रायस्य यमर्दिनी रूपं देहि जयं देहि यशो देहि यशो जहि वन्दिताङ्गियुगे देवी सर्वसौभाग्यदायिनी रूपं देहि जयं देहि यशो देहि यशो जहि अरिन्दरूपचरिते सर्वशत्रुविनाशिनी रूपं देहि जयं देहि यशो देहि यशो जहि न तेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे रूपं देहि जयं देहि यशो देहि यशो जहि सुमध्योवर्तिपूर्वं त्वां चण्डिके व्याधिनाशिनी रूपं देहि जयं देहि यशो देहि यशो जहि चण्डिके सततं जय त्वाम् अर्जयन्देह भक्तितः रूपं देहि जयं देहि यशो देहि यशो जहि देहि सौभाग्यमारोग्यं देहि मे परमं सुखम् रूपं देहि जयं देहि यशो देहि यशो जहि विदेहि दुषतां नाशं विदेहि बलमुच्चगेहि रूपं देहि जयं देहि यशो देहि यशो जहि विदेहि देवि कल्याणं विदेहि परमाश्रियां रूपं देहि जयं देहि यशो देहि यशो जहि सुरासुरशिरो रत्नानिकृष्टचरणे अम्बिके रूपं देहि जयं देहि यशो देहि यशो जहि विद्यावन्तं च सरस्वन्तं लक्ष्मीवन्तं यनं गुरो रूपं देहि जयं देहि यशो देहि यशो जहि प्रचण्डस्य दर्पणे चण्डिके वरदाय मे रूपं देहि जयं देहि यशो देहि यशो जहि चतुर्भुजे चतुर्वक्त्र संस्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि यशो जहि कृष्णाया संस्तुते देवी स्वस्वभक्त्या सदाम्बिके रूपं देहि जयं देहि यशो देहि यशो जहि हिमाचलसुतानाथ संस्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि यशो जहि इन्द्राणि बलसर्वाव पूजिते परमेश्वरी रूपं देहि जयं देहि यशो देहि यशो जहि देवी प्रचण्डदण्ड दैत्यदर्प विनाशिनी रूपं देहि जयं देहि यशो देहि यशो जहि देवी भक्तजनादम दत्तानन्दोदयम्बिके रूपं देहि जयं देहि यशो देहि यशो जहि पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् इदं स्तोत्रं पठेद्वादो महास्तोत्रं पठे नरः सहतो सप्तशते संख्या परमाप्नोति सम्पदाम्। ॐ अथ कीलकम् ॐ अस्य श्रीकीलकमन्त्रस्य शिवऋषिः अणष्टवछन्दः श्रीमहासरस्वती देवता श्रीजगदम्बा सप्तशते पाठाङ्गत्वेन जपे विनियोगः।
ॐ नमः चण्डिकायै मार्कण्डेयोवाच ॐ विशुद्धिज्ञानदेहाय दिव्यचक्षुषे श्रीहाप्रातिनिमित्ताय नमः सोमादधारिणे सर्वमेतद्विजानीयान्मन्त्राणामभिकीलकम् सोऽभिक्षेममवाप्नोति सततं याप्य तत्परः सिद्ध्यन्तु जाननादेने वस्तूनि सकलान्यपि वेदेन सुवधां देवी स्तोत्रमात्रेण सिद्ध्यति न मन्त्रो न शतं तच्च न किञ्चिदविभिद्यते विराजापेन सिद्ध्येत सर्वमुच्चारणादिकम् समग्राणि विसिद्ध्यन्ति लोकशङ्कामिमामहः कृत्वा निमन्त्रयामास सर्वमेवामिदं शुभम् स्तोत्रं ले चण्डिकाय तच्च गोप्तं जगारसः समादेन य पुण्यस्य तां यथावन्नियन्त्रणाम् सोऽपि क्षेममवाप्नोति सर्वमेवं न संशयः कृष्णायामाच सदृशमष्टं ह्यामा समाहितः नदाति प्रतिखण्डादि नान्यदेशा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितम् यो निष्कीलामिधायेन नित्यं जपति संस्फुरम् स सिद्धः स गणः सोऽपि गन्धर्वो जायते नरः नाजयमजर्तस्य भयं क्वापि ह जायते नापविद्यो वशं जातिमिदो मोक्षं वाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वीत न कुर्वाणो विनश्यति ततो ज्ञातेव संहन्नमिदं प्रारभ्यते बुधैः सौभाग्यादि यत्किञ्चित् दृश्यते ललनायने तत्सर्वं तत्प्रसादेन तेन याप्यामिदं शुभम् क्षणेषु याप्यमानेऽस्मिन् स्वते सम्पत्तिरुच्यकैः भवत्येव समग्रापि ततः प्रारभ्यमेव तत् ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानिः परो मोक्षः स्तूयते सानगिं जनैः ॐ श्री महिषासुरमर्दिनी